नमस्काराः। इदं संसद टीवी। स्वागतं भवतां सर्वेषाम्। सम्प्रति संस्कृत संभाषण निमित्तम् आयोजितस्य शिक्षण प्रशिक्षणस्य स्वरूपं पश्यन्ताम्। प्रस्तोता डॉक्टर प्रसून कुमार मिश्र। संस्कृतं परिवर्धनाय विश्व हिंदू परिषद संस्थायाः तत्वावधाने दिल्ली महानगरे वसंत विहार स्थित ललित महाजन सीनियर सेकेंडरी स्कूल मध्ये 11 दिनानि पर्यन्त एकं संस्कृत शिबिरं संयोजितम्। शिबिरे कीदृशं प्रशिक्षणम् अभवत्, शिक्षार्थीनाम् अनुभवस्य कीदृशम्, एतत् सर्वं शिबिरस्य समापन समारोहस्य कार्यक्रमे दृष्टम्। अतः भवन्तः सर्वे आगम्यतां, पश्यन्ताम्। तु प्रथमतया सरस्वती वंदना ऋग्वेदस्य सरस्वती सूक्ततः, पुनश्च यजुर्वेदात् अग्निमन्त्रेण सह दीप प्रज्वलनम्। साक्षान् मूलप्रमाणाय विष्णोरमित तेजसे आद्याय सर्ववेदानां ऋग्वेदाय नमो नमः। लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य प्राध्यापकः प्रोफेसर देवी प्रसाद त्रिपाठी महोदयः यः कार्यक्रमस्य संयोजकः अपि सः महोदयः कार्यक्रमस्य च अतिथिजनानां चापि परिचयम् उक्तवान्। अद्य अस्माकं महत् सौभाग्यम्, अस्माकम् अद्य ये मुख्य अतिथयः सन्ति ते अस्माकं संरक्षकाः विश्व हिंदू परिषदः, ते संयुक्त महामंत्रिणः तथा च विश्व बौद्ध परिषदः ते महामंत्रिणः। सम्प्रति सर्वस्मिन् विश्वे हिंदू इत्यस्मिन् संदर्भे यत् किमपि कार्यं भवति तेषां सर्वेषां मूले एते एव महानुभावाः महर्षयः विज्ञानानंद महाराजा सन्ति। तथा एतेषाम् अध्ययनं खड़गपुर IIT मध्ये जातः। ततः एते स्नातक परीक्षा उत्तीर्णः देशसेवायाम् आगतः। राष्ट्रीय स्वयंसेवक संघस्य प्रचारकत्वेन सर्वप्रथमं कार्यं कृत्वा तदनन्तरं विश्वे हिंदू समस्याः हिंदूनां कृते कुत्रचित् कथंचित् व्यवस्था भवेत्, तेषां समुत्थानं कथं स्यात् इत्यस्मिन् संदर्भे एते सदा चर्चिता भवन्ति। सदा एते सर्वस्मिन् विश्वे परिभ्रमन्ति तथा च कुत्र कथं समायोजनीयम् इत्यस्मिन् संदर्भे एते सदा चिन्तयन्ति। यथा सम्प्रति अस्माकं विश्वविद्यालयेषु भवन्तः सर्वत्र दृश्यन्ते वा या पश्यन्ति, चर्चा भवन्ति। विश्वविद्यालयेषु हिंदू अध्ययनम् एकः विषयः सम्प्रत्येव समायोजितः। तस्य मूलेपि तेषां मूलेपि यदि कश्चन स्यात् तर्हि एते एव महानुभावाः सन्ति। एतेषामेव प्रयासः अस्ति सर्वेषु विश्वविद्यालयेषु हिंदू अध्ययनं वा हिंदू स्टडी इत्यस्मिन् विषये छात्राः पठेयुः, शोधकार्यं कुर्युः। तदनन्तरम् इतः शोधकार्यं कृत्वा विश्वे गच्छेयुः। तदा ते तत्र किं हिंदू अध्ययनविषये कथयिष्यन्ति। तथा तत्र किं भवति सर्वस्मिन् सम्प्रति एते एव महानुभावाः कथयन्ति। सर्वस्मिन् विश्वे कुत्रचित् कुत्रापि हिंदू अध्ययनं के तत्र कारयन्ति। तत्र ये पाश्चात्याः सन्ति, ये ईशायिनः सन्ति, ये मुस्लिम महाभागाः सन्ति, ते तत्र कुर्वन्ति हिंदू अध्ययनं। तत्र ते कथं करिष्यन्ति, तेषां मतो कथं हिंदू अध्ययनम् आगमिष्यति। केवलं हिंदू पद्धति कीदृशी स्यात्, तेषां कथं ते तत्र उपस्थापितम् इति वर्णनं सर्वतः समीचीनं वा असमीचीनम् इति भवद्भिः चिन्तनीयम्। डॉक्टर प्रवेश व्यासः
वर्गविषये सम्पूर्णविवरणं दत्तवान्। कति जनाः कुतः आगतः, किं किं कृतवन्तः इत्यादि। कार्यक्रमः प्रातः 5:00 आरब्धः। 5:00 सर्वेषां जागरणं भवति स्म। 6:00 सर्वे क्रीडाङ्गणे गच्छन्ति स्म। एकात्मता स्तोत्रं भवति स्म। तदनन्तरं योगस्य कक्षा भवति स्म। ततः परं स्नानादिकं कृत्वा अल्पाहारं कृत्वा 9:00 संस्कृतभाषाभ्यासस्य प्रथमसत्रं सार्धैकघण्टापर्यन्तं 10:30 प्रचलति स्म। ततः परम् अर्धघण्टायाः विरामः। अनन्तरं 11:00 संस्कृतव्याकरणस्य कक्षा भवति स्म। ततः परं 12:30 पर्यन्तं व्याकरणकक्षाः। अनन्तरं 1:00 विरामः। 1:00 भोजनं। ततः परं विश्रान्तिः। 3:00 पुनः चर्चासत्रं। परस्परं चर्चा तथा च अभ्यासस्य यत् पठितं तस्य अभ्यासस्य वर्गः आसीत्, सत्रमासीत्। ततः परं बौद्धिकसत्रम् अस्माकं भवति स्म। तत्र प्रत्येकं दिवसे बौद्धिकक्षेत्रेषु विविधाः विद्वांसः समुपस्थिताः। आदौ प्रथमदिवसे उद्घाटनसत्रे माननीयाः आदरणीयाः अस्माकं विश्वहिन्दुपरिषदः संरक्षकाः, संस्कृतायामस्य पालकाः माननीय दिनेशचन्द्र महोदयाः अत्र अस्माभिः उद्बोधनं दत्तवन्तः। द्वितीये च दिवसे बौद्धिकसत्रे तेषामेव उद्बोधनम् आसीत्। तैः राष्ट्रीयस्वयंसेवकसङ्घस्य सम्पूर्णरूपेण परिचयः प्रदत्तः। तृतीयदिवसे श्री विनायकराव देशमुखजी संयुक्तसङ्घटनमहामन्त्रिणः विश्वहिन्दुपरिषदः, ते विश्वहिन्दुपरिषदः समग्ररूपं परिचयं च अस्माकं मध्ये समुपस्थितवन्तः। चतुर्थे दिवसे श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलपतयः आदरणीयाः प्रोफेसर मुरली मनोहर पाठकवर्याः संस्कृतवाङ्मये मानवमूल्यानि इति विषयमधिकृत्य अस्माकम् उद्बोधनं कृतवन्तः। संस्कृतशिबिरम् आयोजितं, बहु कार्यक्रमम् अपि अभवत्, किन्तु शिक्षार्थिनः किं किं पठितवन्तः एतत् सर्वं तु शिक्षार्थीनां मुखात् एव आगच्छति। अतः अनुभवकथनम् एव प्रामाणिकम् इति। सम्भाषणस्य कक्षाः श्रीमन्तः सूर्यमणि भण्डारी महोदयाः स्वीकरोति। सः सम्यक् रूपेण सरलतया हास्यविनोदमाध्यमेन पाठितवन्तः स्मः। अतः तस्य कृते अहम् एकं श्लोकं निवेदयामि। कीदृशो जनोऽयं संस्कृते हि जीव्यते संस्कृतरतः सदा संस्कृते हि भाष्यते वाणी एव व्रियते भाषानेन भुञ्जते सोश्री सूर्यमणिवर्या सर्वदे प्रणम्यते सोश्री सूर्यमणिवर्या सर्वदे प्रणम्यते। अत्र सर्वं व्यवस्था सम्यक् रूपेण प्रचलति। महोदय अपि सर्वान् बिन्दून् सम्यक्तया पाठितवन्तः। एवञ्च बौद्धिकसत्रमपि भविष्यति, भाषाक्रीडा अत्र भविष्यति अभवत्। एवञ्च सर्वं भ्रातरः संस्कृतबान्धवः एवं संस्कृतमाध्यमेन वार्तालाप अत्र प्रचलति। संस्कृतवातावरणं निर्माणं कृतवन्ति। अत्र सर्वान् गुरवः संस्कृतनिमित्तः बहु कार्यं क्रियते। अहमपि संस्कृतस्य प्रचारप्रसारं करिष्यामि। ग्रामे नगरे समस्तराष्ट्रे संस्कृतभवनं रचयामि एवं सङ्कल्पं कृत्वा अहं विरमामि। अत्र आगत्य तु प्रथम नाम दिनद्वयं तु अहम् एतदेव चिन्तितवती किमर्थम् आगता अहं। नाम किमपि नास्ति प्रथम दिनद्वयं। तदा अहं चिन्तितवती किम् अस्ति एतत्, तत्र तु किमपि न प्रचलति इति। परन्तु यदा सत्राणि यदा आरब्धवन्तः तदा अहं ज्ञातवती यत् इदानीं पर्यन्तं ये सत्राणि नाम ये शिबिराणि अहं कृतवती ते सर्वे शिबिराणि नाम प्राथमिकस्तरे सर्वे प्रचलन्ति।
अत्र आगत्य अत्र एतत् शिबिरं दृष्ट्वा अहं ज्ञातवती यत् अत्र सर्वे उच्चस्तरे सर्वे प्रचलन्ति, नाम सर्वे सत्राणि अथवा यत्किमपि कार्याणि प्रचलन्ति सर्वे उच्चस्तरीय सन्ति। अत्र आगत्य अहं नाम मम अभ्यासः अपि सम्यक् रीत्या अभवत्। नाम इतोपि ये यत्किमपि न्यूनः अस्ति मम अभ्यासे अथवा तत्तु अहम् इति मन्ये यत् अत्र आगत्य पूर्णं जाता इति। तर्हि अहं मम भाग्यम् इति अहं नाम मम भाग्यमस्ति यदहं नाम गुरुवर्यः अपि अद्य एव उक्तवती यत् एतत्तु मम भाग्यमस्ति यद् अहम् एतादृशः गुरुवर्यः प्राप्तवती अत्र आगत्य। अहं जगन्मोहन आन्ध्रप्रदेशतः आगतोऽस्मि। सर्वेषां गुरुवर्याणां मम वन्दनानि, छात्राणां सर्वेषां सर्वासां च शुभाभिवन्दनानि। अस्माकं भाग्यवशात् भवद्भिः विश्वहिन्दुपरिषदः संस्कृतविभागे माध्यमेन शिक्षकप्रशिक्षणवर्गाम् 11 दिनपर्यन्तम् अस्मिन् ललितमहाजनसरस्वतीविद्यामन्दिरे सम्यक् चालितवन्तः। अस्माकं कृते संस्कृतसम्भाषणं कर्तव्यम्, एवञ्च कथं वा जनानां कृते अध्यापनीयम् इति सम्यक् बोधितवन्तः। अतः भवतां सर्वेषां कृते धन्यवादान् व्याहरामि। छात्राः सर्वाः छात्राः अपि च समीचीनतया अनुशासनं पालितवन्तः। तेषां सर्वासां कृते च धन्यवादान् व्याहरामि। एवमेव अस्मिन् वर्गे भोजन प्रशिक्षण क्रीडादि व्यवस्थाः बहूनि सन्ति। ये व्यवस्थाः यैः निर्वहिताः ते समीचीनतया प्रेम्णा अनुशासनेन अनुरागेण स्नेहपूर्वकं निर्वाहितवन्तः। अतः तेषां सर्वेषां कृते हृदयपूर्वक धन्यवादान् व्याहरामि। अस्माभिरपि कष्टेन समम् आनन्दमपि अनुभूतम्। अतः वयं तत्र स्थित्वा आनन्दम् अपि च अनुभूतम् अस्माभिः। सर्वेषां पुनः धन्यवादान् व्याहरामि। अस्माकं कृते बहवः उत्कृष्टपुरुषाः आगत्य उपदेशान् दत्तवन्तः। तेषां कृतेपि हृदयपूर्वक धन्यवादान् व्याहरामि। अपि च अस्माकं कृते किञ्चित् विषयपरिज्ञाने एक पुस्तकरूपेण यदि दीयते चेत् बहवः गीताः अत्र अस्माभिः श्रुताः अध्यापिता तत्र तेषाम् अभ्यसनम् अपि कृतम्। अतः सर्वेषां गीतानामपि अस्माकं कृते एक पुस्तकरूपेण दीयते चेत् वरमिति मन्ये। अपि च युष्माकम् अनुग्रहेण आशीर्वचनप्रभावेण च सर्वाश्च छात्राः कार्यक्षेत्रं गत्वा तत्र ग्रामेषु संस्कृतशिक्षणं श्रद्धया कर्तुं पारयामः इति उक्त्वा विरमामि। धन्यवादाः। सर्वप्रथम अस्य वर्गस्य आयां प्रमुखान् सञ्चालकान् पालकान् प्रशिक्षकान् च धन्यवादं ज्ञापयामि। अस्मिन् वर्गे बहूनि सत्राणि सञ्जातानि। संस्कृतसम्भाषणं सत्रं बहु रुचिकरम् आसीत्, परञ्च एकमेव सत्रम् आसीत्। सत्रं द्वयं भवितव्यम् इति अहं मन्ये। वयं पठितवन्तः संस्कृतस्य प्रचारप्रसाराय कथं कार्यं करणीयं, संस्कृतस्य पाठनं कथं करणीयम् इति वयं पठितवन्तः। अस्तु, यदि कथं करणीयं, सरलतया करणीयं, गीतमाध्यमेन करणीयं, अभिनयेन करणीयं, बहूनि वस्तूनि प्रदर्शय करणीयं। कथं करणीयं संस्कृतस्य पाठनं? सरलतया करणीयं। यदि अनेन प्रकारेण वयं पाठनं करणीयं तर्हि सामान्यजनस्य भाषा संस्कृत भविष्यति न वा?
अस्तु। अहं तु अवश्यमेव अग्रे पाठयिष्यामि, वर्गे शिबिरे पाठयिष्यामि, वयम् अपि पाठयिष्यामः इति अहं मन्ये। अनेके छात्राः मम विद्यालयतः आगामी वर्गे आगमिष्यन्ति। अहं निश्चितरूपेण प्रयासं करिष्यामि। यत् शिक्षार्थीनां मुखात् निस्सरति तत् उत्तमम्। वक्तुं शक्नुमः यत् शिबिरं तु बहु उत्तमं। तर्हि शृण्वन्तु सर्वे एकं सम्यक् गीतम्। शक्तियुक्तिसंभृतं भवतु भारतं, शक्तियुक्तिसंभृतं भवतु भारतं, भारतं भारतं भवतु भारतं, भारतं भारतं भवतु भारतं, शस्त्रधारकं शास्त्रधारकं, शस्त्रधारकं शास्त्रधारकं, शस्त्रशास्त्रधारकं भवतु भारतं, शस्त्रशास्त्रधारकं भवतु भारतं, भारतं भारतं भवतु भारतम्। उत्तराखंड प्रान्तस्य डॉक्टर सूर्यमोहन भट्ट महोदयः भाषाविज्ञान विषयस्य गूढस्वरूपम् उक्तवान्। भाषायाः ज्ञानेन सह कथं वार्तालापः भवति, कथं च व्याकरणस्य ज्ञानं विधीयते, तथा च गीतायाः पद्येषु कथं सन्धिः भवति इत्येतेषां विषयाणां तत्र अध्यापनं भवति स्म। मुख्यरूपेण तत्र वाक्यनिर्माणम् अपि अस्मिन् विषये ध्यानं देयम् अस्ति सर्वेषां छात्राणां कृते इति नियमः आसीत्। यथा वाक्येषु कारकाणां प्रयोगः, तथा च क्रियाः कथं प्रयुज्यन्ते अस्मिन् विषये तेषाम् अभ्यासः विधीयते स्म। यथा वयं प्रयुञ्ज्महे बालकः ग्रामं गच्छति। अत्र बालकः कर्तृपदम् अस्ति, ग्रामं कर्मपदम् अस्ति, तथा च गच्छति इति क्रिया वर्तते। अपरं च इदं वाक्यं पुल्लिङ्गस्य वर्तते। यदि अस्य परिवर्तनं स्त्रीलिङ्गे विधीयते तर्हि बालिका पुस्तकं पठति इदं भवति। अनन्तरं यथा सर्वनामवाचकाः शब्दाः ये सन्ति ते त्रिषु लिङ्गेषु प्रचलन्ति। एकः, एका, एकम् इत्येतेषां पदानाम् अपि प्रयोगपाठनम् अभवत्। अपरं च लकारेषु क्रियाणां प्रयोगः कथं भवति, तेषां सिद्धिः कथं भवति, पुरुषाणां प्रयोगः अस्मिन् विषये अवधानं दातव्यं। कदाचित् एवमेव अपि त्रुटिः भवति, अहं गृहं गच्छति, परम् एतत् वाक्यम् अशुद्धं, यतोहि अहम् इति कर्तृपदम् उत्तमपुरुषस्य एकवचने एव भवति। तस्मात् कारणात् क्रिया अपि उत्तमपुरुषस्य एकवचने भविष्यति। अहं गृहं गच्छामि, सः विद्यालयं गच्छति। अनेन प्रकारेण वाक्यानां संयोजनं कथं भवति। अत्र ये छात्राः उपविष्टाः आसन् तैः छात्रैः सर्वैः अभ्यासः अपि विहितः, तैः सम्यक्तया तत्र वाक्यनिर्माणम् अपि विहितम्। अपरं च गीतायाः पद्येषु कथं सन्धेः प्रयोगः भवति। कार्यक्रमस्य मुख्य अतिथि विज्ञानानंद महोदयः। एषः महोदयः IIT खड़गपुरतः पठित्वा स्वदैहिक जीवनयापनतः अग्रे आगत्य
राष्ट्रविषयकचिन्तनं कर्तुं पुनः 10 वर्षाणि पर्यन्त संस्कृतस्य अध्ययनं कृत्वा पुनः स्वसम्पूर्णजीवनं राष्ट्राय समर्पितवान्। सः प्रचारकः च विश्वहिन्दुपरिषदस्य विदेशविभागस्य प्रमुखः अपि अस्ति। भारत की पहचान संस्कृत से है, सारी विद्या हमारा ज्ञान संस्कृत में है। संस्कृत केवल भाषा नहीं है, संस्कृत में संपूर्ण ज्ञान है, लेकिन उसको डेड लैंग्वेज किया कह दिया उन्होंने। और उसका कहने का कारण भी था, हमारी भी दुर्भाग्य परंपरा थी कि संस्कृत कॉलेज में पढ़ते हैं, पढ़ाते हैं विभागाध्यक्ष, लेकिन संस्कृत में कोई बोलते नहीं थे। थर्ड क्लास स्कूलों में जैसे तैसे चटर मटर करके अंग्रेजी अशुद्ध बोलते थे और वो अंग्रेजी का प्रचार हो गया। हम लोगों ने केवल अशुद्धि करके डरा दिया। संस्कृत को मृत लैंग्वेज उन्होंने घोषित कर दी, क्योंकि बोलना चलना बंद हो गया। क्योंकि भाषा किसे कहते हैं? भाषा कथम भाषणात्, भाषा कथम भाषणात्। जब तक आप बोलोगे तो भाषा क्या है? धन्यवाद तो जाता है सबसे पहले विश्व हिंदू परिषद का, जो हमारा भारत संस्कृत परिषद है, उन्होंने प्रारंभ किया। फिर लोक भाषा प्रचार समिति उड़ीसा वालों ने भी दूसरा पुरुषार्थ किया। उसके बाद संस्कृत भारती आ गई। इन लोगों ने संस्कृत भारती तो और बड़े स्तर पर किया। इन तीनों लोगों ने कम से कम अब तो ये कह सकते हैं कि संस्कृत मरी हुई भाषा नहीं है। संस्कृत अब बोलने चालने वाले हजारों लोग हो गए हैं, है ना। क्योंकि मुझे याद है जब मैं गुरुकुल में पढ़ने गया इंजीनियरिंग करने के बाद, तो आचार्य जी ने कंपलसरी कर दिया यहाँ कैंपस में कोई हिंदी नहीं बोलेगा। हैं तो हम लोग फुटबॉल भी खेलते थे भाई, संस्कृत में खेलते थे, लड़ते भी थे संस्कृत में लड़ते थे, है ना। पाद कंदुकम धावय ताड़य पस यही सब करते थे। हैं क्या ऐसा नहीं है? आप प्रयोग करोगे तो सब कुछ संभव है। भाषा संस्कृत में तो बहुत सरल है। संस्कृत में साइंटिफिक लैंग्वेज बहुत सरल है। मैं इसलिए बता रहा हूँ कि वहाँ से तो संस्कृत बाहर आ गया। संस्कृत को थोड़ा और पुरुषार्थ करना है। आपको बता रहा हूँ कि दुनिया में आधुनिक युग में किसी बड़ी भाषा जो मर जाने के बाद जीवित हुई है वह है हिब्रू। यहूदियों की मातृभाषा, प्राचीन भाषा, उनकी धर्म भाषा हिब्रू थी। क्योंकि यहूदियों को 2000 साल तक उनकी मातृभूमि से निकाल दिया गया था, तो उनको अपनी भाषा मर गई थी। संस्कृत की उतनी दुर्गति दुर्दशा नहीं थी, कम से कम अपना धरती तो था। जब इजराइल बना तो यहूदियों में आपस में विवाद था कि यहाँ की नेशनल लैंग्वेज क्या बने, क्योंकि रशियन लोग बोलते रशियन बने, जर्मनी से बोला तो जर्मन बने, अलग अलग सब लोगों ने कहा अलग अलग, किसी में एकता नहीं थी। अंत में निश्चय हुआ कि जो हमारी मरी हुई हिब्रू है इसी को जीवित किया जाए, और उस मरी हुई हिब्रू को उन्होंने जीवित कर दिया। उसको मॉडर्न हिब्रू बना के साइंटिफिक लैंग्वेज बना दिया। सारे यूनिवर्सिटियों में उनकी पढ़ाई हर चीज़ हिब्रू में होती है। इजराइल में हर चीज़ हिब्रू में होती है। और उन्होंने ये भी किया कि दुनिया में कहीं पर भी कोई यहूदी है उसको हिब्रू पढ़ाने का एफर्ट्स किया हर आदमी, क्योंकि उनका भी पूजा पाठ बिना हिब्रू के नहीं चलता। पूजा पाठ तो हिब्रू में ही होगा, शादी ब्याह हिब्रू में होगा। जैसे हमारा कोई भी हो, चाहे दक्षिण पूर्व सब, तो हमारे कर्मकांड पूजा पाठ संस्कृत में है। केंद्रीय संस्कृत विश्वविद्यालये बौद्ध दर्शने चेयर रूपेण ते प्राप्ताः प्रोफेसर काशीराम नौपानी महोदयः नेपालदेशीयः। सः महोदयः अपि तत्र आगतवान्। संस्कृतं नाम दैवीवाक् अन्वाख्याता महर्षिभिः इति पूर्वाचार्यैः उक्तं, परन्तु इदानीं तु लोकभाषारूपेण जनभाषारूपेण अपि आगच्छति। अस्य तात्पर्यमस्ति यत् संस्कृतं नाम दैवीवाक् ये केचन संस्कृतं वदन्ति, यः काश्चन वा वदन्ति, ते ताश्च सर्वे अपि देवताः भवन्ति इति अस्य तात्पर्यम् अहं चिन्तयामि। वस्तुतः अहं बहुधा वदामि वाल्मीकिरामायणस्य प्रसङ्गं। प्राचीनकाले जना वदन्ति इयं लोकभाषा नासीत्। नहीं, लोकभाषा नासीत्, परन्तु राक्षसाः अपि वदन्ति स्म संस्कृतं, वानराः अपि संस्कृतं वदन्ति स्म, महिलाः स्त्रियः संस्कृतं वदन्ति स्म, राजानः पुरुषाः संस्कृतं वदन्ति स्म, देवाः संस्कृतं वदन्ति स्म। प्राचीनकाले यथा रामायणे भवन्तः जानन्ति एव, बहु व्याहरतानेन न किञ्चित् अपभाषितं नूनं व्याकरणं कृत्स्नम् अनेन बहुधा श्रुतम् इति भगवान् रामः लक्ष्मणं वदति हनुमता सह वार्तया अनन्तरं
वार्तायाः अनन्तरं तथैव यदा हनुमान् लङ्कां प्रति गच्छति तदानीं किं विचारयति मनसि कया भाषया अहं भगवत्या जगज्जनन्या सह वदेयं यतोहि यदि वाचं वदिष्यामि द्विजातिरेव संस्कृतां रावणं मन्यमाना मां सीता भीता भविष्यति। किं तात्पर्यं? सीता अपि संस्कृतं वदति, अतएव यदि संस्कृतेन वदामि रावण अपि संस्कृतं वदति सीतया सह। यदि अहमपि वदेयं कदाचित् सीता स्वशरीरपरिवर्तनं विहाय रावण एव आगते इति मत्वा भीता भूयात् तर्हि कया भाषया अहं चिन्तयामि इदानीं मैथिलभाषया कदाचित् हनुमान् वार्ताम् अकरोत् इति अहम् इदानीं चिन्तयामि, यतोहि तत्र रीत्या कदाचित् भाषान्तरस्य अन्यभाषाज्ञानस्य अपि प्रयोगः कदाचित् अन्यथा संस्कृतातिरिक्तस्याः भाषायाः आवश्यकता नास्ति, परन्तु रामायणदर्शनेन ज्ञायते अन्या भाषायाः ज्ञानमपि कदाचित् महत्त्वपूर्णं भवति, तद् विलोक्यते। अस्तु, अधिकं न वदामि। भवतां भवतीनां च सर्वेषां जीवनं संस्कृतमयं स्यात्, समग्रं जगत् भवतां ज्ञानेन प्रकाशितं स्यात्। एतावदुक्त्वा अहं विरमामि। धन्यवादः। राष्ट्रीय संस्कृत आयाम प्रमुखः विशिष्ट अतिथि महोदयः केन्द्रीय संस्कृत विश्वविद्यालयतः कुलपति पदे विराजमानः प्रोफेसर श्रीनिवास महोदयः तत्र आगतवान्। सनातन भाषां वयं विस्मरेम, सनातन भाषा काचित् नष्टा स्यात् तर्हि तत् भाषा निबद्धानि सूत्राण्यपि नष्टानि, तर्हि धर्मतत्त्वानि नष्टानि, तर्हि धर्म एव नश्यति। यदि धर्मः नष्टः तर्हि लोके सुखं न स्यात्। एवञ्च सुखस्य मूलं धर्मः, धर्मस्य मूलम् अर्थः। अर्थः इत्युक्ते अर्थः न अपितु अर्थः, अर्थस्य मूलं शब्दः, शब्दस्तावत् संस्कृतमेव। अतः सनातनधर्मस्य मूलं संस्कृतम्। वर्गाधिकारी महोदयः दीक्षांत भाषणं निमित्तम् उपस्थितः। विश्व हिंदू परिषद के अंतर्गत क्योंकि इस वर्ग का आयोजन हो रहा है, हमारा सबका हिंदवा सोदरा सर्वे, हम भारत माता के पुत्र और पुत्रियां हैं, इसलिए उनकी रक्षा करना और भेदभाव ऊंच नीच उसको ना रखते हुए समानता एवमेव संस्कृत भाषायां सूक्तिरस्ति, सुभाषितमस्ति। क्या है? अनर्घा सुनृतावाणी महदभि संप्रयुज्यते। ये संस्कृत भाषा बहुत कीमती है, अनर्घा श्रेष्ठ वाणी है, इसको जीवन में धारण करना जितना हमने सीखा। कार्यक्रमे शिबिरस्य सम्पूर्णचर्या दृष्टा। जनाः ये संस्कृतं तु जानन्ति स्म किन्तु संस्कृतं वक्तुं न शक्नुवन्ति स्म, ते सर्वे जनाः इदानीं धाराप्रवाहरूपेण संस्कृतं वदन्ति। एतमेव संस्कृतशिबिरस्य मूल उद्देश्यम् आसीत्, अस्ति एवं अग्रे भविष्यति च, यत् पूर्णं जातम्। अस्मिन् कार्यक्रमे इदानीम् एतदेव। पुनर्मिलामः। नमस्काराः।